हरि ओम श्री सत्यनारायण व्रत कथा द्वितीयोऽध्यायः। वृद्ध ब्राह्मण उवाच सत्यनारायणो विष्णुर्वाञ्छितार्थफलप्रदः तस्य त्वं पूजनं विप्र कुरुष्व व्रतमुत्तमं यत्कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः। विधानं च व्रतस्यापि विप्राया भाष्ययत्नतः सत्यनारायणो वृद्धस्तत्रैवान्तरधीयत तद्व्रतं संकरिष्यामि यदुक्तं ब्राह्मणेन वै इति संचिन्त्य विप्रोऽसौ रात्रौ निद्रां न लब्धवान्। ततः प्रातः समुत्थाय सत्यनारायणव्रतं करिष्य इति संकल्प्य भिक्षार्थमगमद्विजः। तस्मिन्नेव दिने विप्रः प्रचुरं द्रव्यमाप्तवान्। तेनैव बन्धुभिः सार्धं सत्यस्य व्रतमाचरत्। सर्वदुःखविनिर्मुक्तः सर्वसम्पत्समन्वितः बभूव सद्विजश्रेष्ठो व्रतस्यास्य प्रभावतः।